श्री संकटनाशन विष्णु स्तोत्रम्। श्री गणेशाय नमः। नारद उवाच पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। संकष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् संकटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। संकष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् संकटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। संकष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् संकटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। संकष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् संकटः पीड्यते कृपया हरेः।
पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे
विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा उवाच नमोऽस्य कुर्मादि नानास्वरूपः सदा भक्तकार्योदया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पेश शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन् सङ्कटः पीड्यते कृपया हरेः। इति श्री विष्णुस्तोत्रम् सम्पूर्णम्।